इदानीं वयं षष्टितमं श्लोकं द्रक्ष्यामः. एतावत् पर्यन्तं दिलीपसिंहयोः दीर्घसंवादः आसीत्. ततः पूर्वं दिलीपस्य गोसेवा, कथं सः सेवितवान्, कथं सुदक्षिणा दिलीपौ धेनोः सायङ्काले स्वागतीकरणं कुरुतः, कथं प्रातः सुदक्षिणा तम् आश्रमबहिर्द्वारपर्यन्तम् अनुसरति, ततः परं दिलीपः छाया इव धेनुम् अनुसरति, तस्य रक्षणं करोति स्म इति अंशान् दृष्टवन्तः. एवं दिलीपेन यदा क्रियमाणमासीत् तदा एकद्वाविंशतितमे दिने, एकविंशति दिनानि व्यतीतानि एवमेव, अकस्मात् कश्चन सिंहः धेनुम् आक्रान्तवान्. तदा धेनुं रक्षितुं दिलीपः बाणम् उत्स्रष्टुम् उद्युक्तः आसीत् बाणमूला तूणीरात्. तदा आश्चर्यं नाम तस्य हस्तः बाणे एव संलग्नः. कथम् एवं जातमस्ति? पराक्रमशाली रघुवंशचक्रवर्तिनः महारथाः स्वयं एकाकी सन् दशसहस्रं योद्धृन् अपि ते पराजयन्ते स्म. एवं सति एतद् कथं सम्भवति इति दिलीपस्य आश्चर्यं. तदा सिंहः वदति, वृथा तव प्रयत्नः इति उक्त्वा स्वपरिचयम् अहं परमेश्वरस्य किं करोस्मि एवं स्वपरिचयम् उक्त्वा ततः परं दीर्घसंवादः इति नवपञ्चाशत् श्लोकान् एवं वयं दृष्टवन्तः. इदानीं पूर्वमेव कविना उक्तमासीत् दिलीपस्य स्वस्याः सेवकस्य भावं जिज्ञासमाना धेनुः काञ्चित् गुहां प्रविष्टवती इति. गङ्गाप्रपातान्तविरूढषष्पम् इति तस्मिन् श्लोके जिज्ञासमाना इति कथनेन एव वयं तत्र अवगतवन्तः यत् स्वयं देवांशः एषा कामधेनु स्वयं दिलीपस्य परीक्षार्थम् इत्थम् अकरोत्. किन्तु दिलीपः तु एतद् न ज्ञातवान्, सः सिंहः आक्रान्तवान् अस्ति, ततः धेनोः रक्षणं करणीयम् इति तत्परः सन् यथाशक्ति यथामति यथा पराक्रमं सः प्रयत्तवान्. किमर्थं यथाशक्ति इति अत्र उच्यते इति चेत् अपरिमितशक्तिमान् सः, किन्तु मायया उद्भावितः सिंहः, स्वयं परमेश्वरेण प्रेषितः, तर्हि तत्र मनुष्यस्य परिमितिः भवति. अतः एव उक्तं यथाशक्ति यथा मति सः प्रयत्तवान्. अन्ततो गत्वा सिंहः तथा अस्तु, यथा भवान् इच्छति तथैव भवतु, तन्नाम कीर्तिशेषः भवतु. कीर्तिशेषः इत्युक्ते यः कोऽपि प्रशस्तं जीवनं करोति तर्हि तस्य मरणानन्तरमपि कीर्तिशेषः अभूत् इति वदन्ति. सः तस्य स्थूलशरीरं पञ्चत्वं गच्छति, किन्तु तस्य कीर्तिः लोके अवशिष्यते एव. तर्हि मम कीर्ति
शरीरे मम यशःशरीरे दयां कुरु मम स्थूलशरीरं मा पश्य इति दिलीपस्य कथनम् आसीत् किल यदि त्वं मम मित्रं मम हितैषी च तर्हि मम यशःशरीरे त्वया दयितव्यम् इति उक्तवान् खलु तत् इदानीं दिलीपस्य आकांक्षा इदानीं सफला जाता इव सिंहः तथास्तु इति उक्तवान् तर्हि दिलीपः किं कृतवान् स्वशरीरं मांसपिण्डम् इव सिंहसमीपम् अनयत् अनेन कविना कवेः विवक्षा अस्ति यत् दिलीपः अत्यन्तं निर्ममः भूत्वा सिंहसमीपं स्वशरीरमेव अनयत् समर्पितवान् किन्तु आश्चर्यं नाम तत्र सिंहः अपि नास्ति सिंहस्य पतनं कुतः सिंहः एव नास्ति चेत् तस्य पतनं कुतः न सम्भवति एव किल तर्हि किं जातं सिंहस्य पतनं न अभवत् पुष्पाणां पतनम् अभवत् के कृतवन्तः विद्याधराः खेचराः ते एवं कृतवन्तः इदानीं वयं श्लोकं पश्यामः तस्मिन् क्षणे पालयितुः प्रजानाम् तस्मिन् क्षणे पालयितुः प्रजानाम् उत्पश्यतः सिंहनिपातमुग्रम् उत्पश्यतः सिंहनिपातमुद्रम् उग्रम् अवाङ्मुखस्योपरि पुष्पवृष्टिः अवाङ्मुखस्योपरि परिपुष्पवृष्टिः पपात विद्याधरहस्तमुक्ता पपात विद्याधरहस्तमुक्ता समग्रं श्लोकं पठामि तस्मिन् क्षणे पालयितुः प्रजानाम् उत्पश्यतः सिंहनिपातमुग्रम् अवाङ्मुखस्योपरि पुष्पवृष्टिः पपात विद्याधरहस्तमुक्ता पदच्छेदं पश्यामः तस्मिन् क्षणे पालयितुः प्रजानाम् उत्पश्यतः सिंहनिपातम् उग्रम् अवाङ्मुखस्य उपरि पुष्पवृष्टिः पपात विद्याधरहस्तमुक्ता अन्वये इदानीं क्रियापदं किम् इति द्रष्टव्यम् पपात इति क्रिया लिट् लकारे अपतत् इति अर्थः का पपात पुष्पवृष्टिः पपात कीदृशी पुष्पवृष्टिः विद्याधरहस्तमुक्ता पुष्पवृष्टिः पपात कुत्र पालयितुः उपरि पालयिता दिलीपः पालकः इति अर्थः तस्य उपरि कासां पालयितुः प्रजानां कीदृशस्य पालयितुः अवाङ्मुखस्य पुनः कीदृशस्य उत्पश्यतः किम् उत्पश्यतः सिंहनिपातम् कीदृशं सिंहनिपातम् उग्रम् कदा पपात तस्मिन् क्षणे इदानीम् अन्वयः तस्मिन् क्षणे यदा दिलीपः स्वदेहम् आमिषपिण्डम् इव सिंहसमीपम् उपानयत् तदा उग्रं सिंहनिपातम् उत्पश्यतः उग्रम् इत्युक्ते भयङ्करं भीमं सिंहनिपातं सिंहस्य अवपातः सिंहस्य आक्रमणम् उत्पश्यतः इत्युक्ते निरीक्षमाणः निरीक्षमाणस्य उत्पश्यति इत्युक्ते ऊर्ध्वं पश्यति तन्नाम नेत्राभ्यां न मनसा तद् अग्रे एतदेव भवति इति निरीक्षते स तदत्र उच्यते उत्पश्यतः
अत्र उपरि पश् उपरि पश्यन् इति अर्थः न निरीक्षमाणस्य उत्प्रेक्षमाणस्य एवम् इदमेव अग्रे भवति इति. किन्तु तस्य नेत्रे उपरि न पश्यतः, कुत्र? भूमिं पश्यतः, अवाङ्मुखस्य अधोमुखस्य, मुखम् अधः अस्ति. तन्नाम सः आत्मानं समर्पितवान्, ततः परं संशयस्य वा पुनः जीवनं भवति वा इति आशया वा सः कुत्रापि न पश्यति. इदानीं सिंहस्य इच्छा, सः यत् किमपि इच्छति तद् करोतु इति. अवाङ्मुखस्य प्रजानां पालयितुः महाराजस्य उपरि विद्याधरहस्तमुक्ता पुष्पवृष्टिः पपात. आकाशे विद्याधराः किन्नराः सञ्चरन्ति, तेषां हस्तैः पुष्पाणि मोचितानि. सा पुष्पवृष्टिः तस्य उपरि अपतत्. इदानीं प्रतिपदार्थं पश्यामः. तस्मिन् क्षणे यदा दिलीपः स्वदेहार्पणाय सिंहम् उपागच्छत् तदा उग्रं सिंहनिपातं भयंकरं सिंहस्य अवपतनम्. निपातः पुल्लिङ्गशब्दः, पतनं ल्युट् प्रत्ययान्तं नपुंसकलिङ्ग, आक्रमणम्. उत्पश्यतः उत्प्रेक्षमाणस्य निरीक्षमाणस्य प्रतीक्षमाणस्य मनसा पश्यति इति. अत्र मनसा अग्रे इदमेव भवति इति. पश्यतः अवाङ्मुखस्य अधोमुखस्य प्रजानां पालयितुः उपरि नराणां पतिः, नरपतिः किल सः, प्रजानां पालयिता, पालयितृशब्दः, प्रजानां पालयितुः उपरि नराणां पत्युः उपरिष्टात्. अत्र सुन्दरप्रयोगः अस्ति. प्रजानां पालयिता तस्य उपरि विद्याधराः किमर्थं पुष्पवृष्टिम् अकुर्वन्? सः प्रजापालकस्य धर्मं पालितवान् इति. यदा यत्र यत्र धर्मः पालितः भवति तत्र देवाः नन्दन्ति, देवांशाः नन्दन्ति, तत्र प्रसादः भवति. एवं दिलीपेन प्रजापालकत्वं, पालकत्वधर्मं, धर्मम् अत्र दिलीपः तस्य आचरणं कृतवान्. अतः विद्याधराः पुष्पवृष्टिम् अकुर्वन्. विद्याधराः के? देवयोनिविशेषाः, देवाः एव न, किन्तु मनुष्याणाम् अपेक्षया इतोपि तेषां प्राशस्त्यं भवति. केचन देवांशाः भवन्ति, देवयोनिविशेषाः, तेषां करैः अवकीर्णं पुष्पवर्षणम्. अन्ये के एतादृशाः भवन्ति इत्युक्ते विद्याधराः, अप्सरसः, यक्षाः, रक्षांसि, गन्धर्वाः, किन्नराः, पिशाचाः, कुह्यकाः, सिद्धः इति. एते देवयोनयः इति अमरकोशे अस्ति. पुष्पाणां वृष्टिः, पुष्पवृष्टिः सा हि पपात, पुष्पवर्षणम् अपतत् अभवत्. इदानीं वयं तात्पर्यं पश्यामः. स्वदेहार्पणं कृत्वा धेनोः संरक्षणे तत्परः दिलीपराजः आमिषस्य पिण्डम् इव स्वशरीरं सिंहाय उपानयत्. तस्मिन् क्षणे अधोमुखः दिलीपः भयङ्करं सिंहाक्रमणं प्रतीक्षमाणः आस्ते, तत्रैव उपविष्टः आस् उपवेशने. किन्तु
अहो आश्चर्यम् इदं प्रवृत्तं यत् विद्याधराणां हस्तैः मुक्ता मुक्तं कोमलं पुष्पवर्षणं तस्य उपरि अपतत्। भयंकरस्य सिंहस्य पतनं न अभवत्, कोमलपुष्पाणां पतनम् अभवत् इति अत्र एतदेव वैचित्र्यम् इति अत्र काले महाभागस्य टीकायाम् उक्तमस्ति। उग्रे सिंहनिपाते शङ्किते सति पुष्पवृष्टिः पपात इति वैचित्र्यम्। प्रतिपदार्थं दृष्टवन्तः वयं, पदविवरणं पश्यामः। सिंहनिपातम्, सिंहस्य निपातः, सिंहनिपातः तम्। उत्पश्यतः, ऊर्ध्वं पश्यति इति उत्पश्यति। उत्पश्यन् शब्दः शत्रुप्रत्ययान्तं पदं, तकारान्तः पुल्लिङ्गः उत्पश्यत् शब्दः शत्रुरूपम्। एतद् षष्ठी विभक्तिः एकवचनम्। अवाङ्मुखस्य, अवाक् मुखं यस्य, सः अवाङ्मुखः तस्य। अत्र बहुव्रीहिः, यस्य मुखम् अवाक् अधः अस्ति। पालयितुः, पालयितृशब्दः ऋकारान्तशब्दः, तृच् प्रत्ययान्तं पदम्। अत्रैव नुल् प्रत्ययः भवति चेत् पालकः इति भवति। कर्त्रर्थे तृच्, कर्त्रर्थे नुल् च इति प्रत्ययद्वयमपि भवति। अत्र तृच् प्रत्ययः, पालयितृशब्दः, अत्र षष्ठी विभक्तिः एकवचनम्। विद्याधरहस्तमुक्ता, विद्याधराणां हस्ताः, विद्याधरहस्ताः, विद्याधरहस्तैः मुक्ता, विद्याधरहस्तमुक्ता। पुष्पवृष्टिः इति स्त्रीलिङ्गशब्दः, तस्य विशेषणं, विशेषणपदं विद्याधरहस्तमुक्ता पुष्पवृष्टिः। पुष्पाणां वृष्टिः, पुष्पवृष्टिः। पपात पतिल् गतौ, लिट् प्रथमपुरुष एकवचनरूपम्। अत्र विद्याधरविषये कश्चन सङ्ग्रहः अस्ति, पश्यामः। विद्यां मन्त्रादिकं धरति इति विद्याधरः, कामरूपी खेचरः। विद्याधराः कामरूपी खेचराः भवन्ति, तथैव अन्ये अपि। देवयोनिविशेषः, अस्मिन् लोके गणशः तानि मन्त्रविद्याविचारिणां, विद्याधरस्तथान्येऽपि विद्याबलसमन्विताम् इति वायुपुराणे उक्तं तेषां विषये। मन्त्रविद्या बलं तेषां भवति। श्रीमद्वाल्मीकिरामायणे तथैव च भोजचम्पु चम्पाम् अस्माभिः दृष्टम् आसीत् यत् खेचराः, एवं ये देवयोनिविशेषाः भवन्ति किल, ते कथम् आञ्जनेयस्य मनसि स्थितां शङ्कां दूरीकृतवन्तः। स्वयम् आगत्य साक्षात् पुरतः न, किन्तु आञ्जनेयेन तेषां वचनानि, संवादं श्रुतम्। लङ्कादहनानन्तरं यदा श्री हनुमान् किञ्चित् खेदम् अनुभूतवान् स्वस्य कर्मणा, कदाचित् मया अविचिन्त्य कार्यं कृतं वा, सीता सुरक्षिता स्यात् वा इति तस्य मनसि भ्रमः, तस्य मनसि आशंका, मया समीचीनतया कृतं वा न वा, एतद् कार्यम् उचितं वा न वा इति स्वयं सः चिन्तयन् एकत्र उपविष्टः। तदा सः न जानाति सीतादेवी कथमस्ति अशोकवनिकायाम् इति, किन्तु लङ्कादग्धा इति तु सः प्रत्यक्षं, सः एव सर्वं कृत्वा आगतवान्। तदा
ఆకాశే కిన్నరాః విద్యాధర సదృశాః పరస్పరం సంవాదం కృత్వా ఆశ్చర్యం అనుభవంతి. తే కిం వదంతి స్మ? తత్ర తే వదంతి, అహో విస్మయం నామ లంకా దగ్ధా కింతు సీతా న దగ్ధా. తదా సహ దీర్ఘ నిశ్వసితం కృత్వా సహ ఆశ్వాసనం ప్రాప్తవాన్, యత్ మయా యద్ కృతం తద్ సీతాదేవ్యాః ఆపదే న జాతం, తస్సా సురక్షితా ఇతి జ్ఞాత్వా సహ సమాధానం ప్రాప్నోత్. ఏవం ఏతే ఖేచరాః భవంతి. పునరపి ఏకవారం శ్లోకం పశ్యామః. తస్మిన్ క్షణే పాలయితుః ప్రజానాం ఉత్పశ్యతః సింహనిపాతముగ్రం అవాంగ్ముఖస్యోపరి పుష్పవృష్టిః పపాత విద్యాధరహస్తముక్తా. శాంతి మంత్రేణ సమాపయామా. సుఖినః సర్వే సంతు నిరామయాః, సర్వే భద్రాణి పశ్యంతు మా కశ్చిత్ ప్రభావే. ఓం శాంతి శాంతి శాంతి.